ब्रह्म पुराणम चतुस्सप्तत्यधिकशततमोऽध्याय गंगा सागर संगम वर्णनम ब्रह्मोवाच सासंगता पूर्वम् अपां पतिं तं गंगासुराणामपि वंदनीया देवैश्च सर्वैरनुगम्यमाणा संस्तूयमाना मुनिभिर्मरुद्भिः वसिष्ठजाबाले सयाज्ञवल्क्य क्रत्वंगिरो दक्ष मरीचि वैष्णवाः शाता तपःशौनक देवरात भृग्वग्निवेश्यात्रे मरीचि मुख्याः सुधूत पापा मनुगौतमादयः सकौशिकास्तुम्बरो पर्वताद्याः अगस्त्य मार्कण्ड सपिप्पलाद्याः सगालवायोग परायणाश्च सभामदेवांगिर सोत भार्गवाः स्मृति प्रवीणा श्रुतिभिर्मनोज्ञाः सर्वे पुराणार्थ विदो बहुज्ञास् ते गौतमीं देव नदीं तु गत्वा स्तोष्यन्ति मन्त्रे श्रुतिभिः प्रभूतैर् हृद्यैश्च तुष्टैर्मुदितैर्मनोभिः तां संगतां वीक्ष्य शिवो हरिश्च आत्मानमादर्श यतां मुनिभ्यः तथा मरास्तो पितृभिश्च दृष्टो स्तुवन्ति देवो सकलार्तिहारिणो आदित्या वसवो रुद्रा मरुतो लोकपालकाः कृतांजलि पुटा सर्वे स्तुवन्ति हरिशंकरो संगमेषु प्रसिद्धेषु नित्यं सप्तसु नारद समुद्रस्य च गंगाया नित्यं देवो प्रतिष्ठितो गौतमेश्वर आख्यातो यत्र देवो महेश्वरः नित्यं सन्निहितस्तत्र माधवो रमया सह ब्रह्मेश्वर इति ख्यातो मयैव स्थापितः शिवः लोकानाम् उपकारार्थम् आत्मन कारणान्तरे चक्रपाणिरिति ख्यातः स्तुतो देवैर्मया सह तत्र सन्निहितो विष्णोर्देवैः सह मरुद्गणैः ऐन्द्रतीर्थम् इति ख्यातं तदेव हयमूर्धकम् हयमूर्धा तत्र विष्णोस्तन्मूर्धनि सुरापि सोमतीर्थम् इति ख्यातं यत्र सोमेश्वरः शिवः इन्द्रस्य सोमश्रवसो देवैश्च ऋषिभिस्तथा प्रार्थितः सोम एवादाविन्द्रायेन्दोपरिस्रव सप्तदिशो नानासूर्याः सप्तहोतार ऋत्विजः देवा आदित्या ये सप्त तेभिः सोमाभिरक्षन् इन्द्रायेन्दोपरिस्रव यत्ते राजं श्रुतं हवेस्तेन सोमाभिरक्षणः अरातीवामात्तस्तारेन्मोचन किञ्चन मम इन्द्रायेन्दो परिस्रव ऋषे मन्त्रकृतां स्तोमैः कश्यपोद्वर्धयन् गिरः सोमं नमस्य राजानं यो जग्
यज्ञे वीरो धाम्पतेर इंद्रायेन्दो परिस्रव कारुरहं ततो भिष गोपल प्रक्षिणी नना नाना धियो वसुयवो नुगा इव तस्तिमा इंद्रायेन्दो परिस्रव एवमुक्त्वा च ऋषिभिः सोमं प्राप्य च वज्रिणे तेभ्यो दत्त्वा ततो यज्ञः पूर्णो जातः शतक्रतोः तत्सोमतीर्थम् अख्यातम् आग्नेयम् पुरतस्तु तत् अग्निरिष्ट्वा महायज्ञैर्मामाराध्य मनीषितम् संप्राप्तमान मत्प्रसादात् अहम् तत्रैव नित्यशः स्थितो लोकोपकारार्थम् तत्र विष्णु शिवस्तथा तस्मादाग्नेयमख्यातम् आदित्यम् तदनन्तरम् यत्रादित्यो वेदमयो नित्यमेति उपासितुम् रूपांतरेण मध्याह्ने द्रष्टुं मां शंकरं हरिं नमस्कार्यस्तत्र सदा मध्याह्ने सकलो जनः रूपेण केन सविता समायातीत्यनिश्चयात् तस्माद् आदित्यमाख्यातं बार्हस्पत्य मनंतरम् बृहस्पति सुरै पूजां तस्मात्तीर्थादवापः ईजे च यज्ञान् विविधान् बार्हस्पत्यं ततो विदुः तत्तीर्थस्मरणादेव ग्रहशान्तिर्भविष्यति तस्मादप्यपरं तीर्थम् इन्द्रगोपेन गोत्तमे प्रतिष्ठितं महालिंगं कस्मिंश्चित् कारणांतरे हिमालयेन तत्तीर्थं अद्रितीर्थं तदुच्यते तत्र स्नानं च दानं च सर्वकामप्रदं शुभम् एवं सा गौतमी गंगा ब्रह्माद्रैश्च विनिसृता यावत् सागरगा देवी तत्त तीर्थानि कानि चेत् संक्षेपेन मयोक्तानि रहस्यानि शुभानि च वेदे पुराणे ऋषिभिः प्रसिद्धा या गौतमी लोक नमस्कृता च तुम कथम तामति सुप्रभावाम् अशेषतो नारद कस्य शक्तिः भक्त्या प्रवृत्तस्य यथा कथञ्चिन् नैवापराधोऽस्ति न संशयोत्र तस्माच्च धिङ्मात्र मतिप्रयासात् संसूचितं लोकहिताय तस्याः कस्तस्या प्रतीतीर्थं तु प्रभावं वक्तुमीश्वरः अपि लक्ष्मीपतिर्विष्णोरलं सोमेश्वरः शिवः क्वचित् कस्मिंश्च तीर्थाणि कालयोगे भवन्ति हि गुणवन्ति महाप्राज्ञ गौतमी तु सदानृणाम् सर्वत्र सर्वदा पुण्या कोण्व्यस्य गुणकीर्तनम् सर्वत्र सर्वदा पुण्या कोण्व्यस्य गुणकीर्तनम् वक्तुं शक्तस्ततस्तस्यै नम इत्येव युज्यते वक्तुं शक्तस् ततस्तस्यै नम इत्येव युज्यते इति श्रीभ्राह्म्ये महापुराणे चतुःसप्तत्यधिकशततमोऽध्यायः